देवी कवचा ओम अस्या श्रीदेवी कवचस्या ब्रह्मा ऋषिः अनुष्टुप छन्दश्चामुण्डा देवता श्रीदेवी प्रीत्यर्थं सप्तशती पाठंग जपे विनियोगः। ओम नमश्चण्डिकायै। ओम मार्कण्डेय उवाच ओम यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्यकस्यचिदख्यातं तन्मे ब्रूहि पितामहः। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतापकारकं दिव्यस्तु कवचक पुण्यं तत्शृणुष्व महामुने। प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुशवाणेति चतुर्थकं पंचमं स्कंदमातेति षष्ठं कात्यायनी तथा सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता। उक्तन्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तो शत्रुमद्धागतारणे विषमे दुर्गमे चैव भयात्ताः शरणं गताः न ते संजयते किंचि दशुभं रणसङ्कटे आपदं न च पश्यन्ति शोक दुःख भयङ्करीं यैस्तु भक्त्या स्मृता नित्यं ते समृद्धि प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसि तन्न संशयः। प्रेतसंस्थादु चामुण्डा वाराही महिषासना ऐन्द्रियगज समारूढ़ा वैष्णवी गरुड़ासना नारसिंही महावीर्या शिवदूती महाबला महेश्वरी वृषारूढ़ा कौमारी शिखिवाहना लक्ष्मी पद्मसना देवी पद्महस्ता हरिप्रिया श्वेत रूपाधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंसो समारूढ़ा सर्वाभरणभूषिता इत्येतामादरः सर्वः सर्वयोगो समन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता श्रेष्ठैश्च मौक्तिकैः सर्वा दिव्यहारा प्रलम्बिभिः इन्द्रनीलैर्महानीलैः पद्मरागैः सुशोभनैः दृश्यन्ते रथमारूढा दिव्या क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुषलायुधां खेटकं तमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तनामाभयाय च धारयन्त्येदं नित्यं देवानां च हिताय वै। नमस्तेऽस्तु महारुद्रे महाघोर पराक्रमे महाबले महोत्साहे महाभय विनाशिनी त्राहि मां देवी दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यं रक्षतु मामिन्द्री आग्नेयमग्निदेवता दक्षिणे वधुवाराही नैऋत्यं खड्गधारिणी प्रदिच्छं वारुणी रक्षेत् भयभ्यं मृगवाहिनी उदिच्छं पादुकौ वेरी ऐशान्यं शूलधारिणी ऊर्ध्वं ब्रह्माणि रक्षेत् अधस्तद् वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा सर्ववाहना जया मामग्रतः पातु विजया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे च पराजिता शिखां मे द्युतिनी रक्षे दुमामूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षति यशस्विनी नेत्रयोश्चित्रनेत्रा च यमभरणादु पार्श्वगे त्रिनेत्रा च त्रिशूलेन भ्रुवोर्मध्ये चरणिका शंखिनी चक्षुषर्मध्ये स्तोत्रयद्वारवासिनी कपालं कालिका रक्षेत् कर्णं मूले तु शंकरी नासिकायां सुगन्धा च उत्तरस्थे च चर्चिका अधरे चामृता बाला ज्यवायं च सरस्वती दन्तान् रक्षतु कौमारी कर्णदेशे तु चण्डिका खण्डिकां चित्रखण्डा च महामाया च तालुके कावक्षी चिरुकां रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायन भद्रकाली च
वृषभंशे धनुर्धरी नीलग्रीवा वैकण्ठे नलिकान्नलकुवरी स्कन्धखड्गिनी रक्षेत् बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् दंविगा चाङ्गुलीषु च नखशूलेश्वरी रक्षेत् कुक्षौ रक्षेत् नरेश्वरी स्तनौ रक्षेत् महादेवी मनः शोको विनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा मेढ्रं रक्षतु दुर्गन्धा पायुं मे गुह्यवाहिनी काट्यां भगवती रक्षेत् दुरुं मे वेगवाहना जंघे महाबला रक्षेत् जानू माधव नायिका गुल्फयोर्नारसिंही च पादपृष्ठे तु कौशिकी पादंगुली श्रीधरी च तलं पातालवासिनी नखान्दंष्टकराली च केशंश्चैर्बोद्धकेशिनी रोमकूपेषु कौमारी त्वचं योगेश्वरी तथा रक्तमज्जावसामं स्यन्यस्थिमेदं श्रीपार्वती अन्ध्राणि कारणत्री च पित्तञ्जमुकुटेश्वरी पद्मावती पद्मकोशे कफे चूड़ामणिस्तथा ज्वालामुखी नखज्वाला मवेद्या सर्वसन्धिषु शुक्लं ब्रह्माणि मे रक्षेत् छायं छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्षन्मे धर्मधारिणी प्राणापानौ तथा व्यागा मुदानन्द समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याण शोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षन्नारायणी सदा आयुरक्षतु वाराही धर्मं रक्षतु पार्वती यशा कीर्तिं च लक्ष्मीं च सदा रक्षतु वैष्णवी गोत्रमिन्द्राणि मे रक्षेत् पशून् रक्षेत् च चण्डिका पुत्रान् रक्षेर्महालक्ष्मीर्भार्यं रक्षतु भैरवी धनेश्वरी धनं रक्षेत् कौमारी कन्यकं तथा पन्थानं शुभदा रक्षेत् मार्गं क्षेमं करी तथा राजद्वार महालक्ष्मीर्बीजया सर्वदा स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी सर्वरक्षा कर्म पुण्यं कवचं सर्वदा जपेत् इदं रहस्यं विप्रर्षे भक्त्या तव मयोदितं पादमेकं न गच्छेत्तो यदिच्छेच्छुभमत्मनः कवचेन भृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभस्य विजयः सर्वकालिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परामैश्वर्यमतुलां प्राप्स्यसे भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेन भृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् पयतो नित्यां त्रिसन्ध्यं सद्यान्वितः दैवी कला भवेत् तस्य त्रैलोक्ये च पराजितः जीवेत् वर्षशतं सग्र मपो मृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कीर्तिमं चैव यद्विषाम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचरः खेचरश्चैव कुलजश्च पदेशिकः सहजा कुलजा माला डाकिनी शाकिनी तथा अंतरिक्षाचला घोरा डाकिन्यश्च महारवः ग्रहा भूतपिशाचश्च यक्षगन्धर्व राक्षसः ब्रह्मराक्षसवेतालः कुसुमार्णा भैरवादयः नश्यन्ति दर्शनं तस्य कवचेन भृतो हि यः मानोन्नतिर्भवेद्राज्ञ स्तेजवृद्धिः परा भवेत् यशो वृद्धिर्भवेत् पुंसां कीर्तिवृद्धिश्च जायते तस्मात् जपेत् सदा भक्त्या कवचं कामदं मुने जपेत् सप्तशतीं चरणे कृत्वा तु कवचं पुरा निर्विघ्नेन भवेत् सिद्धेस् चरणिजापा समुद्भवा यावत् भूमण्डलं धत्ते सा शैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहन्ते परमं स्थानं सुरैरपि सुदुर्लभं
प्राप्नोति पुरुषो नित्यां महामोह प्रसादतः तत्र गच्छति गत्वासौ पुनश्चागमनं नहि लभते परमं स्थानं शिवेन समतं व्रजेत्। श्रीमार्कण्ड पुराणे श्रीहरब्रह्मविद्यां